जय गुरुजी। अथ श्री शिवमहापुराणे चतुर्थ्या कोटिरुद्रसंहिता अथ चत्वारिंशोऽध्यायः। ऋषयो ऊचु सूत ते वचनं श्रुत्वा परानन्दं वयं गता वस्तरात् कथय प्रीत्या तदेव व्रतमुत्तमं कृतं पुराचने केनेह सुतैतैद्रव्रतमुत्तमं कृत्वाप्यज्ञानतश्चैव प्राप्तं किं फलमुत्तमं। सूत उवाच श्रूयतां ऋषयः सर्वे कथयामि पुरातनम् इतिहासं निषादस्य सर्वपापप्रणाशनं। पुरा कश्चिद्वने बिल्लो नाम्ना ह्यासीद गुरुद्रुह कुटुम्बी बलवान् क्रूरकर्मपरायण निरन्तरं वने गत्वा मृगान् हन्ति स्म नित्यश चौर्यं च विविधं तत्र करोति स्म वने वसन् बाल्यादारभ्य तेनेह कृतं किञ्चित् शुभं नहि महान् कालो व्यतीयाय वने तस्य दुरात्मन कदाचित् शिवरात्रिश्च प्राप्तासीत् तत्र शोभना न दुरात्मा स्म जानाति महध्वनि निवासकृत एतस्मिन् स्मये पिल्लो मात्रा पित्रा स्त्रिया तथा प्रार्थितश्च क्षुधाविष्टैर्भक्ष्यं देहि वनेचर इति सम्प्रार्थितः सोऽपि धनुरादाय सत्वरं जगाम मृगहिंसार्थं बैभ्राम सकलं वनं देवयोगात्तदा तेन न प्राप्तं किञ्चिदेव हि अस्तं प्राप्तस्तदा सूर्य स वै दुःखमुपागत किं कर्तव्यं क गन्तव्यं न प्राप्तं मेद्य किञ्चन बालाश्च ये गृहे तेषां किं पित्रोश्च भविष्यति मदीयं वै कलत्रं च तस्या किञ्चिदविष्यति किञ्चित् गृहीत्वा हि मया गन्तव्यं नान्यथा भवेत् इत्थं विचार्य सव्याद्यो जलाशय समीपग जलावतरणं यत्र तत्र गत्वा स्वयं स्थित अवश्य मन्त्र कञ्चिद्वै जीवश्वैवागमिष्यति तं हत्वा स्वगृहं प्रीत्या यास्मामि कृतकार्यक इति मत्वा स वै वृक्षम् एकं बिल्वेति संज्ञकं समार्युहं स्थितस्तत्र जलमादाय बिल्लक कदा यास्यति कश्चिद्वै कदा हन्यामहं पुनः इति बुद्धिः समास्थाय स्थितोऽसौ तृषान्वितः तद्रात्रौ प्रथमे यामे मृगीत्वेका समागता तृषार्ता चकिता सा च प्रोत्फालं कुर्वती तदा तां दृष्ट्वा च तदा तेन तद्वद्धार्थं मथोषर संहष्टेन द्रुतं बाणं धनुषि स्वे हि सन्दधे इत्येवं कुर्वतस्तस्य जलं बिल्वदनानि च पतितानि ह्यत्यस्तत्र शिवलिङ्गमभूत्तत यामस्य प्रथमस्यैव पूजा जाता शिवस्य च तन्महिमा हितस्यैव पातकं गलितं तदा तत्रत्यं चैव तच्छब्दं श्रुत्वा सा हरिणीभिया व्यादं दृष्ट्वा व्याकुला हि वचनं चेदमब्रवीत् मृगयुवाच किं कर्तुमिच्छसि व्याद सत्यं वद समाग्रत तच्छ्रुत्वा हरिणी वाक्यं व्यादो वचनमब्रवीत् व्याद उवाच कुटुम्बं क्षुधितं मेघ्य हत्वा त्वां तर्पयाम्यहं दारुणं तद्वच श्रुत्वा
दृष्ट्वा तं दुर्धरं स्खलं किं करोमि क गच्छामि ह्युपायं रचयाम्यहम् इत्थं विचार्य सा तत्र वचनं चेदमब्रवीत्। मृग उवाच मन्मांसेन सुखं ते स्यात् देहस्यानर्थकारिण अधिकं कं महत्पुण्यं धन्याहं नात्र संशय उपकारकस्यैव यत्पुण्यं जायते स्त्विह तत्पुण्यं शक्यते नैव वक्तुं वर्षशतेरपि परन्तु शिशवो मेघ वर्तन्ते स्वाश्रमीखिला भगिन्येतान् समर्प्य प्रायास्ये स्वामिनेऽथवा न मे मिथ्यावचस्त्वं हि विजानीह वनेचर आयास्येह पुनश्वाहं समीपं तेन संशय स्थिता सत्येन धरणी सत्येनैव च वारिधि सत्येन जलधारश्च सत्ये सर्वं प्रतिष्ठितं। सूत उवाच इत्युक्तोऽपि तत्तया व्याधो न मेने तद्वचो यदा तदा सुविस्मिता भीता वचनं साब्रवीत् पुनः। मृग उवाच शृणु व्याध प्रवक्ष्यामि शपथं हि करोम्यहम् आगच्छेयं यथा तेन समीपं स्वगृहाद्रता ब्राह्मणो वेदविक्रेता सन्ध्याहीनस्त्रीकालकं स्त्रियस्वस्वामिनोऽभ्याज्ञां समुल्लषयक्रियान्विता कृतघ्ने चैव यत्पापं विमुखे हरे द्रोहिणश्चैव यत्पापं धर्मलङ्घने विश्वासघातके यच्च तथा वैचलकर्तिरि तेन पापेन लिम्पामि यद्यहं नागमे पुनः इत्यादनेकशपथं मृगी कृत्वा स्थिता यदा तदा व्याध स विश्वस्य गच्छेति गृहमब्रिवत्। मृगीहृष्टा जलं पीत्वा गताश्वाश्रममण्डलं तावच्च प्रथमो यामस्तस्य निन्द्रा विना गत तदीया भगिनी या वै मृगी च परिभाविता तस्या मार्गं विचिन्वन्ति या जगाम जलार्थिनी तां दृष्ट्वा च स्वयं बिल्लो कार्षिद्वानस्य कर्षणं पूर्ववज्जलपत्राणि पतितानि शिवोपरि यामस्य च द्वितीयस्त तेन शम्भोर्महात्मनः पूजा जाता प्रसंगेन व्याधस्य सुखदायिनी मृगी सा प्राह तं दृष्ट्वा किं करोषि वनेचर पूर्ववत् कथितं तेन तच्छ्रुत्वाहं मृगी पुनः धन्याहं ब्रूयता व्याध सफलं देहधारणम् अनित्येन शरीरेण उपकारो भविष्यति परन्तु मम बालाश्च गृहे तिष्ठन्ति चार्भका भर्त्रेतांश्च समर्येव ह्यागमिष्याम्यहं पुनः। व्याध उवाच त्वया चोक्तं न मन्येऽहं हन्मि त्वां नात्र संशय तच्छ्रुत्वा हरिणी प्राह शपथं कुर्वती हरे। मृग उवाच शृणु व्याध प्रवक्ष्यामि नागच्छेयं पुनर्यदि वाचा विचलितो यस्तु सुकृतं तेन हारितं परिणीतां स्त्रियं हित्वा गच्छत्यन्यां च य पुमान् वेदधर्मसमुल्लङ्घ्य कल्पितेन च यो व्रजेत् विष्णुभक्तिसमायुक्तः शिवनिन्दा करोति य पितृक्षयाहमासाद्य शून्यं चैवाक्रमेदिह कृत्वा च परितापं हि करोति वचनं पुनः
तेन पापेन लिम्पामि नागशेयं पुनर्यदि। सूत उवाच इत्युक्तश्च तया व्याद्यो गच्छेत्याह मृगीं च सा मृगी च जलं पीत्वा हृष्टागच्छत्स्वमाश्रमम्। तावद्द्वितीयो यामो वै तस्य निद्रां विना गत। एतस्मिन् समये तत्र प्राप्ते यामे तृतीयके ज्ञात्वा विलम्बं चकितस्तदन्वेषण तत्पर। तद्यामे मृगमद्राक्षि जलमार्गगतं ततः पुष्टं मृगं च तं दृष्ट्वा ह्यष्टो वनचरः वै शरं धनुषि सन्ध्याय हन्तु तं हि प्रचक्रमे। तदैव कुर्वतस्तस्य बिल्वपत्राणि कानिचित् तत्प्रारब्धवशाद्विष्णो पतितानि शिवोपरि। तेन तृतीययामस्य तद्रात्रौ तस्य भाग्यतः पूजाज्ञाता शिवस्यैव कृपालुत्वं प्रदर्शितं। श्रुत्वा तत्र च तं शब्दं किं करोषीति प्राहस। कुटुम्बार्थमहं हन्मि त्वां व्याधश्चेति सोऽब्रवीत्। तच्छ्रुत्वा व्याधवचनं हरिणो ह्यष्टमानस द्रुतमेव च तं व्याधं वचनं चेदमब्रवीत्। हरिण उवाच धन्योऽहं पुष्टिमानद्य भवर्तुक्तिर्भविष्यति। यस्यागमनोपकारार्थं तस्य सर्वं वृथा गतं। यो वै सामर्थ्ययुक्तश्च नोपकारं करोति वै तत्सामर्थ्यं भवेद् व्यर्थं परत्र नरकं व्रजेत्। परन्तु बालकान् स्वाश्व समर्प्य जननीं शिशून् आश्वास्याप्यथतान् सर्वान् नागमिष्याम्यहं पुनः। इत्युक्तस्तेन स व्याध्यो विस्मितोऽतीव चेतसि मनाकशुद्धमना नष्ट पापपूज्यो वचोब्रवीत्। व्याध उवाच ये समागताश्चात्र ते सर्वे त्वया यथा कथयित्वा गता ह्यत्र नायान्त्यद्यापि वच्चका। त्वं चापि सङ्कटे प्राप्तो व्यले किं च गमिष्यसि। मम सञ्जीवनं चाद्य भविष्यति कथं मृग उवाच शृणु व्याध प्रवक्ष्यामि नानृतं विद्यते मयि। सत्येन सर्वं ब्रह्माण्डं तिष्ठत्येव चराचरं। यस्य वाणी व्यलीका हि तत्पुण्यं गतिलं क्षणात्। तथापि शृणु वै सत्यां प्रतिज्ञां मम भिल्लक। सन्ध्यायां मैथुने दस्रे शिवरात्र्यां च भोजने कुटसाक्ष्ये नासहारे सन्ध्याहीने द्विजे तथा। शिवहीनं मुखं यस्य नोपकर्ता क्षमोऽपि सन्। पर्वणि श्रीफलस्यैव त्रोटने भक्षणे असम्पूज्य शिवं भस्म रहितश्वान्भुकचय। एतेषां पातकं मे स्यात् नागच्छेयं पुनर्यदि। सूत उवाच इति श्रुत्वा वचस्तस्य गच्छ शीघ्रं समाव्रज। स व्याधेनैव मुक्तस्तु जलं पीत्वा गतो मृग। ते सर्वे मीलितास्तत्र स्वाश्रमे कुतसुप्रणा। वृतानं चैव तं सर्वं श्रुत्वा सम्यक् परस्परं गन्तव्यं निश्चयेनेति सत्यपाशेन यन्त्रिता। आश्वास्य बालकींस्तत्र गन्तुमुत्कष्ठितास्तदा। मृगी ज्येष्ठा च या तत्र स्वामिनीं वाक्यमब्रवीत्। त्वां विना बालका ह्यत्र कथं स्थास्यन्ति वै मृग। प्रथमं तु मया तत्र प्रतिज्ञा च कृता प्रभो। तस्मान्मया च गन्तव्यं
भवद्भव्यास्थियतामिह। इति तद्वचनं श्रुत्वा कनिष्ठा वाक्यमब्रवीत्। अहं वत्सेविका वाद्य गच्छामि स्थीयतां त्वया। तच्छ्रुत्वा च मृगः प्राह गम्यते तत्र वै मया। भवत्योत्तिष्ठतां चात्र मातृतः शिशुरक्षणं। तत्स्वामी वचनं श्रुत्वा मेनाते तन्न धर्मत। प्रोचु प्रीत्या स्वभर्तारं वैद्यये जीवितं च दिक्। बालानाश्वास्यतास्तन्त्र समर्प्य सहवासिन। गतास्ते सर्व एवाशु यत्रास्ते व्याधसत्तम। ते बाला अपि सर्वे वै विलोक्यानुसमागता। एतेषां या गतिः स्याद्वै यस्माकं सा भवत्वित्। तान् दृष्ट्वा हर्षितो व्याध्यो बाणं धनुषि सन्ददे। पुनश्च जलपत्राणि पतितानि शिवोपरि। तेन जाता चतुर्थस्य पूजायामस्य वै शुभा। तस्य पापं तदा सर्वं भस्मसादभवत्क्षणात्। मृगी मृगश्चोश्वोचु शीघ्रं वै व्याधसत्तम। अस्माकं सार्थकं देहं कुरु त्वं हि कृपां कुरु। इति तेषां वचः श्रुत्वा व्याध्यो विस्मयमागत। शिवपूज्या प्रभावेण ज्ञानं दुर्लभमाप्तवान्। एते धन्या मृगाश्चैव ज्ञानहीना ससुस्मता। स्वीयेनैव शरीरेण परोपकरणे रता। मानुष्यं जन्म सम्प्राप्य साधितं किं मयाधुना। परकीयं च सम्पीय शरीरं पोषितं मया। कुटुम्बं पोषितं नित्यं कृत्वा पापान्यनेकश। एयं पापानि हा कृत्वा का गतिर्मे भविष्यति। कां वा गतिं गमिष्यामि पातकं जन्मतः कृतम्। इदानीं चिन्तयाम्येवं दिक् च जीवनं मम। इति ज्ञानं समापन्नो बाणं संवारयंस्तदा। गम्यतां च मृगश्रेष्ठा धन्यास्थ इति चाब्रवीत्। इत्युक्ते च तदा तेन प्रसन्न शङ्करस्तदा। पूजितं च स्वरूपं हि दर्शयामास सम्मतम्। सम्पृश्य कृपया शम्भुस्तं व्याधं प्रीतितो ब्रवीत्। वरं भूहि प्रसन्नोऽस्मि व्रतेनानेन भिल्लक। व्याधोऽपि शिवरूपं च दृष्ट्वा भुक्तो भवत्क्षणात्। पपात शिव पादाग्रे सर्वप्राप्तमिति ब्रुवन्। शिवोऽपि सुप्रसन्नात्मा नाम दत्त्वा गृहेति च। विलोक्य तं कृपादृष्ट्या तस्मै दिव्यान् वरान् दत्तात्। शिव उवाच शृणु व्याधाद्य भोगान्स्त्वं भुक्ष्व दिव्यान्यस्थेसितान्। राजधानीं समाश्रित्य शृङ्गवे पुरे पराम्। अनपाया वंशवृद्धि श्लाघनीयसुरैरपि। गृहे रामस्तव व्याध समायास्यति निश्चितं। करिष्यति त्वया मैत्रीं मद्भक्तः सहकारक। मत्सेवासक्तचेतास्त्वं मुक्तिं यास्यसि दुर्लभाम्। सूत उवाच एतस्मिन्नन्तरे ते तु कृत्वा शङ्करदर्शनं। सर्वं प्रणम्य सन्मुक्तिं मृगयोने प्रपेदिरे। विमानं च समारुह्य दिव्यदेहा गतास्तदा। शिवदर्शनमात्रेण शापमुक्ता दिवङ्गता। व्याधेश्वर शिवो जातः पर्वतेऽव्यर्बुदाचले। दर्शनान् पूजनात् सद्यो भुक्तिमुक्तिप्रदायक। व्याध्योऽपि तद्दिनानन्नुन् भोगान् ससुरसत्तम। भुक्त्वा रामकृपां प्राप्य शिवसायुज्यमाप्तवान्।
अज्ञानात् सव्रतच्चैतर् कृत्वा सायुज्यमात्पवान् किं पुनर्भक्तिसम्पन्ना यान्ति तन्मयतां शुभां विचार्य सर्वशास्त्राणि धर्माश्चैवाप्यनेकश शिवरात्रिव्रतमिदं सर्वोत्कृष्टं प्रकीर्तितं व्रतानि विविधान्यत्र तीर्थानि विविधानि च दानानि च विचित्राणि मखाश्च विविधास्तथा तपासिं विविधान्येव जपाश्चैवाप्यनेकश नैतेन समतां यान्ति शिवरात्रिव्रतेन च तस्माच्छुभतरं चैतत् कर्तव्यं हितमिप्सुभिः शिवरात्रिव्रतं दिव्यं भुक्तिमुक्तिप्रदं सदा एतत्सर्वसमाख्यातां शिवरात्रिव्रतं शुभं व्रतराजेति विख्यातं किमन्यश्रोतुमिच्छसि। इति श्रीशिवमहापुराणे चतुर्थ्याकोटिरुद्रसंहितायां व्यादेश्वरमाहात्म्य शिवरात्रिव्रतमाहात्म्यवर्णनं नाम ४४ अध्यायः। जय गुरुजी।